ओम आभ्याय स्वसमेतुते विश्वदस्वमवृष्णीयं भवावाजस्वन्नते क्षीरेण स्नापयामि नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैष शिवतमा शिवं भगवते धनुः शिवा शरव्याया तवतया नो रुद्रमुदया या ते रुद्र शिवा तनूरघोरा पापकाशिनी त्वया नस्तनवासिन्तमया गिरिशन्तापिताकसीः यामिषं गिरिशन्तहस्तेऽभिवर्षस्तवे शिवाङ्गिरित्रतां कुरु माहि गुंसे पुरुषं दिगत शिवेन वचसा त्वा गिरिशाच्छावदामसि हितानः सर्वमिध्यगत यक्ष्मगुं सुमनाहसत् अध्यवोचदधिवक्तात्तमोधैर्योऽभिषग हयङ्गश्च सर्वान् गम्भयं सर्वाश्च यातु धान्यः असव्यश्चाम्रो अरुणौ तव बृहस्वमङ्गलः ये चेमागं रुद्राभितो दिक्षश्रिता सहस्रशो वै सागुंषेणहीमहे असव्यो वसर्पतिनीलग्रीवो विलोहितः उदैनं गोपालृषन्नदृशङ्गलहार्यः उदैनं विश्वाभूतानि सदृष्टमृडयातिनः नमो अस्तु नीलग्रीवाय नमो नमः सेनाभ्यश्च नमो नमः क्षत्रुभ्यः सङ्गहीतृभ्यश्च नमो नमः स्तक्षद्भ्यो रथकारेभ्यश्च नमो नमः कुलालेभ्यः कर्वारेभ्यश्च नमो नमः पुण्यश्चेभ्यो मधुमत्पार्थिवगुम्रजः मधुद्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागम् अस्तु सूर्यः मा दीर्घाव भवन्तु नः मधुना स्नापयामि मित्राय वरुणाय वायवे बृहस्पते मधुमां पताब्जः सर्गर्या स्नापयामि मूलेन शुद्धोदकेन स्नापयामि स्वादुपवस्त्र दिव्याय जन्मने स्वादरिन्द्राय शोभितनाम्ने स्वाधर्मित्राय वरुणाय वायवे बृहस्पतये मधुमां पताभ्यः शर्कर्या स्नापयामि मूलेन शुद्धोदकेन स्नाशिकारिषद दध्ना स्नापयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वस्य विदोत्पुनः त्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः मधुनक्तमुषोदशि मधुमत्पार्थिवगुम्रजः मधुद्योरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागम् अस्तु सूर्यः मा दीर्घावो भवन्तु नः मधुना स्नापयामि మెల్లగా వెయ్యాలా दिव्याय जन्मने स्वादुल्लाय शोभितनाम्ने स्वादुमित्राय वरुणाय वायवे बृहस्पते